ओके. हो. ओम श्री परमात्मने नमः. ओम श्री परमात्मने नमः. अथ गजेंद्र मोक्षः. अथ गजेंद्र मोक्षः. नारद उवाच. नारद उवाच. याञ्जप्यान् भगवद्भक्त्या जपयन् भगवद्भक्त्या याञ्जप्यान् भगवद्भक्त्या जपा जप्यान् भगवद्भक्त्या प्रह्लादो दानवो जपत्. प्रह्लादो दानवो जपत्. प्रह्लादो दानवो जपत्. प्रह्लादो दानवो जपत्. याञ्जप्यान् भगवद्भक्त्या जप्यान् भगवद्भक्त्या प्रह्लादो दानवो जपत्. प्रह्लादो दानवो जपत्. गजेन्द्रमोक्षणादिस्तु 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 चतुरस्तान् वदस्व मे. चतुरस्तान् वदस्व मे. चतुरस्तान् वदस्व मे. चतुरस्तान् वदस्व मे. गजेन्द्रमोक्षणादिस्तु गजेन्द्रमोक्षणादिस्तु चतुरस्तान् वदस्व मे. चतुरस्तान् वदस्व मे. याञ्जप्यान् भगवद्भक्त्या जप्यान् भगवद्भक्त्या प्रह्लादो दानवो जपत्. प्रह्लादो दानवो जपत्. गजेन्द्रमोक्षणादिस्तु गजेन्द्रमोक्षणादिस्तु चतुरस्तान् वदस्व मे. चतुरस्तान् वदस्व मे. पुलस्त्य उवाच. पुलस्त्य उवाच. शृणुष्व कथयिष्यामि शृणुष्व कथयिष्यामि. जप्यानेतांस्तपोधन. जप्यानेतांस्तपोधन. शृणुष्व कथयिष्यामि शृणुष्व कथयिष्यामि. जप्यानेतांस्तपोधन. जप्यानेतांस्तपोधन. दुःस्वप्ननाशो भवति. दुःस्वप्ननाशो भवति. दुःस्वप्ननाशो भवति. दुःस्वप्ननाशो भवति. यैरुक्तैः संश्रुतैः स्मृतैः. यैरुक्तैः संस्कृतैः स्मृतैः. यैरुक्तैः संश्रुतैः स्मृतैः. यैरुक्तैः संस्कृतैः स्मृतैः. दुःस्वप्ननाशो भवति. दुःस्वप्ननाशो भवति. यैरुक्तैः संश्रुतैः स्मृतैः. यैरुक्तैः संस्कृतैः स्मृतैः. शृणुष्व कथयिष्यामि शृणुष्व कथयिष्यामि. जप्यानेतांस्तपोधन. जप्यानेतांस्तपोधन. दुःस्वप्ननाशो भवति. दुःस्वप्ननाशो भवति. यैरुक्तैः संश्रुतैः स्मृतैः. यैरुक्तैः संस्कृतैः स्मृतैः. गजेन्द्रमोक्षणं त्वादौ गजेन्द्रमोक्षणं त्वादौ शृणुष्व तदनन्तरम्. शृणुष्व तदनन्तरम्. गजेन्द्रमोक्षणं त्वादौ गजेन्द्रमोक्षणं त्वादौ शृणुष्व तदनन्तरम्. शृणुष्व तदनन्तरम्. सारस्वतं ततः पुण्यौ सारस्वतं ततः पुण्यो पापप्रशमनौ स्तवौ.
पापप्रशमनौ स्तवौ सारस्वतं ततः पुण्यौ सारस्वतं ततः पुण्यौ पापप्रशमनौ स्तवौ पापप्रशमनौ स्तवौ गजेन्द्रमोक्षणं त्वादौ शृणुष्व गज तदनन्तरम् गजेन्द्रमोक्षणं त्वादौ शृणुष्व तदनन्तरम् सारस्वतं ततः पुण्यौ पापप्रशमनौ स्तवौ सारस्वतं ततः पुण्यौ पापप्रशमनौ स्तवौ सर्वरत्नमयः श्रीमान् सर्वरत्नमय श्रीमान् सर्वरत्नमयः श्रीमान् सर्वरत्नमय श्रीमान् श्रीकूटो नाम पर्वतः स्त्रीकोटो नाम पर्वतः स्त्रीकूटो नाम पर्वतः त्रिकोटो नाम पर्वतः सर्वरत्नमयः श्रीमान् सर्वरत्नमय श्रीमान् श्रीकूटो नाम पर्वतः त्रिकूटो नाम पर्वतः सुतः पर्वतराजस्य सुतः पर्वतराजस्य सुतः पर्वतराजस्य सुतः पर्वतराजस्य सुमेरोर्भास्करद्युतेः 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 सुतः पर्वतराजस्य सुतः पर्वतराजस्य सुमेरोर्भास्करद्युतेः सुमेरोर्भास्करद्युतेः सर्वरत्नमयः श्रीमान् श्रीकूटो नाम पर्वतः सर्वरत्नमय श्रीमान् त्रिकोटो नाम पर्वतः सुतः पर्वतराजस्य सुमेरोर्भास्करद्युतेः सुतः पर्वतराजस्य सुमेरोर्भास्करद्युतेः क्षीरोदज्जलविच्चग्रैर् क्षीरोदज्जलविच्चैग्रैर् विच्चग्रैर क्षीरो विच्चग्रैर् ग्रैर करायचं हा ग्रैर् क्षीरोदजलविच्चग्रैर क्षीरोदजलविच्चैर्ग्रैर् क्षीरोद विच्चग्रैर् हा, क्षीरोदजलविच्चग्रैर क्षीरोदजलविच्चग्रैर् बरोबर धौता हा धौतामलशिलातलः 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 क्षीरोदजलविच्चग्रैर क्षीरोदजलविच्चग्रैर् धौतामलशिलातलः धौतामलशिलातलः उत्थितः सागरं भित्त्वा उत्थितसागरं भित्त्वा देवर्षिगणसेवितः देवर्षिगणसेवितः उत्थितः सागरं भित्त्वा उत्थितसागरं भित्त्वा देवर्षिगणसेवितः देवर्षिगणसेवितः क्षीरोदज्जलविच्चग्रैर्धौतामलशिलातलः क्षीरोदजलविच्चग्रैर्धौतामलशिलातलः उत्थितः सागरं भित्त्वा देवर्षिगणसेवितः उत्थितसागरं भित्त्वा देवर्षिगणसेवितः खूप छान. ओम श्री परमात्मने नमः. अथ गजेन्द्रमोक्षः. नारद उवाच
याञ्जप्यान् भगवद्भक्त्या प्रह्लादो दानवो जपत्। गजेन्द्रमोक्षणादींस्तु चतुरस्तान् वदस्व मे। पुलस्त्य उवाच शृणुष्व कथयिष्यामि जप्यानेतांस्तपोधन। दुःस्वप्ननाशो भवति यैरुक्तैः संश्रुतैः स्मृतैः। गजेन्द्रमोक्षणं त्वादौ शृणुष्व तदनन्तरं। सारस्वतं ततः पुण्यौ पापप्रशमनौस्तवौ। सर्वरत्नमयः श्रीमान् स्त्रीकूटो नाम पर्वतः। सुतः पर्वतराजस्य सुमेरोर्भास्करद्युतेः। क्षीरोदजलविच्चग्रैर्धौतामलशिलातलः। उत्थितः सागरं भित्त्वा देवर्षिगणसेवितः। अप्सरोभिः परिवृत्त श्रीमान् प्रस्रवणाकुलः। गन्धर्वैः किन्नरैर्यक्षैः सिद्धचारणपन्नगैः। विद्याधरैः सपत्नीकैः संयतैश्च तपस्विभिः। वृकद्वीपी गजेन्द्रैश्च वृतगात्रो विराजते। पुन्नागैः कर्णिकारैश्च बिल्वामलकपाटलैः। चूतनीपकदम्बैश्च चन्दनागुरुचम्पकैः। शालैस्तालैस्तमालैश्च सरलार्जुनपर्पटैः। तथान्यैर्विविधैर्वृक्षैः सर्वतः समलङ्कृतः। नानाधात्वङ्कितैः शृङ्गैः प्रस्रवद्भिः समन्ततः। शोभितो रुचिरप्रख्यैः स्त्रिभिर्विस्तीर्णसानुभिः। मृगैः शाखामृगैः सिंहैर्मातङ्गैश्च सदा मदैः। जीवं जीवकसङ्घुष्टैश्चकोरशिखिनादितैः। तस्यैकं काञ्चनं शृङ्गं सेवते यं दिवाकरः। नानापुष्पसमाकीर्णं नानागन्धाधिवासितं। द्वितीयं राजतं शृङ्गं सेवते यन्निशाकरः। पाण्डुराम्बुदसङ्काशं तुषारचयसन्निभं। वज्रेन्द्रनीलवैडूर्यतेजोभिर्भासयन् तृतीयं ब्रह्मसदनं प्रकृष्टं शृङ्गमुत्तमं। न तत्कृतघ्नाः पश्यन्ति न नृशंसा न नास्तिकाः। नातप्ततपसो लोके ये च पापकृतो जनाः। तस्य सानुमतपृष्ठे सरकाञ्चनपङ्कजं कारण्डवसमाकीर्णं राजहंसोपशोभितं। कुमुदोत्पलकल्हारैः पुण्डरीकैश्च मण्डितं। कमलैः शतपत्रैश्च काञ्चनैः समलङ्कृतं। पत्रैर्मरकतप्रख्यैः पुष्पैः काञ्चनसन्निभैः। गुल्मैः कीचकवेणूनां समन्तात् परिवेष्टितं। तस्मिन् सरसि दुष्टात्मा विरूपोऽन्तर्जलेशयः। आसीत् ग्राहो गजेन्द्राणां रिपुराकेकरेक्षणः। अथ दन्तोज्ज्वलमुख कदाचित् गजयूथपः। मदस्रावी जलाकाङ्क्षी पादचारीव पर्वतः। वासयन्मदगन्धेन गिरिमैरावतोपमः। गजो ह्यञ्जनसङ्काशो मदाच्चलितलोचनः। तृषितः पातु कामोऽसौ अवतीर्णश्च तज्जलं। सलिलपङ्कजवने युथमध्यगतश्चरन्। गृहीतस्तेन रौद्रेण ग्राहेणाव्यक्तमूर्तिना। पश्यन्तीनां करेणूनां क्रोशन्तीनां च दारुणं। व्रियते पङ्कजवने ग्राहिणातिबलीयसा। वारुणैः संयतपाशैर्विद्युन्मानैश्च
निष्प्रयत्नगतिकृतः वेष्टयमानसुघोरैस्तु पाशैर्नागो दृढैस्तथा विस्फुर्य च यथा शक्ति विक्रोशंश्च महारवान् व्यथितः स निरुत्साहो गृहीतो घोरकर्मणा परमापदमापन्नो मनसा चिन्तयद्धरिं स तु नागवरश्रीमान् नारायणपरायणः तमेव शरणं देवं गतः सर्वात्मना तदा एकात्मा निगृहीतात्मा विशुद्धेनान्तरात्मना जन्मजन्मान्तराभ्यासात् भक्तिमान् गरुडध्वजे नान्यं देवं महादेवात् पूजयामास केशवात् मथितामृतफेनाभं शङ्खचक्रगदाधरं सहस्रशुभनामानम् आदिदेवम् अजं विभुं प्रगृह्य पुष्कराग्रेण काञ्चनं कमलोत्तमम् आपद्विमोक्षम् अन्विच्छन् गजस्तोत्रमुदीरयत् गजेन्द्र उवाच ॐ नमो मूलप्रकृतये अजिताय महात्मने अनाश्रिताय देवाय निःस्पृहाय नमोऽस्तु ते नम आद्याय बीजाय आर्षेयाय प्रवर्तिने अनन्तराय चैकाय अव्यक्ताय नमो नमः नमो गुह्याय गूढाय गुणाय गुणवर्तिने अप्रतर्क्या प्रमेयाय अतुलाय नमो नमः नमः शिवाय शान्ताय निश्चिन्ताय यशस्विने सनातनाय पूर्वाय पुराणाय नमो नमः नमो देवाधिदेवाय स्वभावाय नमो नमः नमो जगत्प्रतिष्ठाय गोविन्दाय नमो नमः नमोऽस्तु पद्मनाभाय नमो योगोद्भवाय च विश्वेश्वराय देवाय शिवाय हरये नमः नमोऽस्तु तस्मै देवाय निर्गुणाय गुणात्मने नारायणाय विश्वाय देवानां परमात्मने नमो नमः कारणवामनाय नारायणायामितविक्रमाय श्रीशार्ङ्गचक्रासि गदाधराय नमोऽस्तु तस्मै पुरुषोत्तमाय गुह्याय वेदनिलयाय महोदराय सिंहाय दैत्यनिधनाय चतुर्भुजाय ब्रह्मेन्द्ररुद्रमुनिचारणसंस्तुताय देवोत्तमाय वरदाय नमोऽच्युताय नागेन्द्रदेहशयनासनसुप्रियाय गोक्षीरहेमशुकनीलघनोपमाय पीताम्बराय मधुकैटभनाशनाय विश्वाय चारुमुकुटाय नमो जराय नाभिप्रजातकमलस्थचतुर्मुखाय क्षीरोदकार्णविनिकेतयशोधराय नानाविचित्रमुकुटाङ्गदभूषणाय सर्वेश्वराय वरदाय नमो वराय भक्तिप्रियाय वरदीप्तसुदर्शनाय फुल्लारविन्दविपुलायतलोचनाय देवेन्द्रविघ्नशमनोद्यतपौरुषाय योगेश्वराय विरजाय नमो वराय ब्रह्मायनाय त्रिदशायनाय लोकाधिनाथाय भवापनाय नारायणायात्महितायनाय महावराहाय नमस्करोमि कूटस्थमव्यक्तम् अचिन्त्यरूपं नारायणं कारणम् आदिदेवं युगान्तशेषं पुरुषं पुराणं तं देवदेवं शरणं प्रपद्ये योगेश्वरं चारुविचित्रमौलिम् अज्ञेयमग्रयं प्रकृतेः परस्थं क्षेत्रज्ञमात्मप्रभवं वरेण्यं तं वासुदेवं शरणं प्रपद्ये अदृश्यमव्यक्तम् अचिन्त्यमव्ययं महर्षयो ब्रह्ममयं सनातनं
वदन्ति यं वै पुरुषं सनातनं तं देवगुह्यं शरणं प्रपद्ये। यदक्षरं ब्रह्म वदन्ति सर्वगं निशम्य यं मृत्युमुखात् प्रमुच्यते। तमीश्वरं तृप्तमनुत्तमैर्गुणैः परायणं विष्णुमुपैमि शाश्वतं। कार्यं क्रियाकारणमप्रमेयं हिरण्यबाहुं वरपद्मनाभं। महाबलं वेदनिधिं सुरेशं व्रजामि विष्णुं शरणं जनार्दनं। किरीटकेयूरमहार्हनिष्कैर्मण्युत्तमालङ्कृतसर्वगात्रं पीताम्बरं काञ्चनभक्तिचित्रं मालाधरं केशवमभ्युपैमि। भवोद्भवं वेदविदां वरिष्ठं योगात्मनां साङ्ख्यविदां वरिष्ठम् आदित्यरुद्राश्विवसुप्रभावं प्रभुं प्रपद्येच्युतमात्मवन्तम्। श्रीवत्साङ्कं महादेवं देवगुह्यमनौपमं प्रपद्ये सूक्ष्ममचलं वरेण्यमभयप्रदं। प्रभवं सर्वभूतानां निर्गुणं परमेश्वरं प्रपद्ये मुक्तसङ्गानां यतीनां परमां गतिं। भगवन्तं गुणाध्यक्षम् अक्षरं पुष्करेक्षणं शरण्यं शरणं भक्त्या प्रपद्ये भक्तवत्सलं। त्रिविक्रमं त्रिलोकेशं सर्वेषां प्रपितामहं योगात्मानं महात्मानं प्रपद्येऽहं जनार्दनम्। आदिदेवम् अजं शम्भुं व्यक्ताव्यक्तं सनातनं नारायणमणीयान्सं प्रपद्ये ब्राह्मणप्रियम्। नमो वराय देवाय नमः सर्वसहाय च प्रपद्ये देवदेवेश मणीयान्समणोः सदा। एकाय लोकतत्त्वाय परतः परमात्मने नमः सहस्रशिरसे अनन्ताय महात्मने। त्वामेव परमं देवं ऋषयो वेदपारगाः कीर्तयन्ति च यं सर्वे ब्रह्मादीनां परायणं। नमस्ते पुण्डरीकाक्ष भक्तानामभयप्रद सुब्रह्मण्य नमस्तेऽस्तु त्राहि मां शरणागतम्। पुलस्त्य उवाच भक्तिं तस्यानुसञ्चिन्त्यं नागस्यामोघसम्भवः प्रीतिमान् भवद्विष्णु शङ्खचक्रगदाधरः। सान्निध्यं कल्पयामास तस्मिन् सरसि केशवः गरुडस्थो जगत्स्वामी लोकाधारस्तपोधनः। ग्राहग्रस्तं गजेन्द्रन्तं तं च ग्राहं जलाशयात् उज्जहाराप्रमेयात्मा तरसा मधुसूदनः। स्थलस्थं धारयामास ग्राहं चक्रेण माधवः मोक्षयामास नागेन्द्रं पाशेभ्यः शरणागतम्। स हि देवलशापेन हुहुर्गन्धर्वसत्तमः ग्राहत्वमगमत्कृष्णात् वधं प्राप्य दिवङ्गतः। गजोऽपि विष्णुना स्पृष्टो जातो दिव्यवपुः पुमान् आपद्विमुक्तौ युगपत् गजगन्धर्वसत्तमौ। प्रीतिमान् पुण्डरीकाक्ष शरणागतवत्सलः अभवत्त्वथ देवेशस्ताभ्यां चैव प्रपूजितः। इदं च भगवान् योगी गजेन्द्रं शरणागतं प्रोवाच मुनिशार्दूल मधुरं मधुसूदनः। श्रीभगवानुवाच ये मां त्वाञ्च सरश्चैव ग्राहस्य च विदारणं गुल्मकी च करेणूनां रूपं मेरोः सुतस्य च अश्वत्थं भास्करं गङ्गां नैमिषारण्यमेव च संस्मरिष्यन्ति मनुजा प्रयता स्थिरबुद्धयः कीर्तयिष्यन्ति भक्त्या च श्रोष्यन्ति च शुचिव्रताः। दुःस्वप्नो नश्यते तेषां सुस्वप्नश्च भविष्यति मात्स्यं कौर्मं च वाराहं
वामनं तार्क्ष्यमेव च नारसिंहं च नागेन्द्रं सृष्टिप्रलयकारकम् एतानि प्रातरुत्थाय संस्मरिष्यन्ति ये नराः सर्वपापै प्रमुच्यन्ते पुण्यं लोकमवाप्नुयुः। पुलस्त्य उवाच एवमुक्त्वा ऋषिकेशो गजेन्द्रं गरुडध्वजः स्पर्शयामास हस्तेन गजं गन्धर्वमेव च ततो दिव्यवपुर्भूत्वा गजेन्द्रो मधुसूदनं जगाम शरणं विप्र नारायणपरायणः ततो नारायणः श्रीमान् मोक्षयित्वा गजोत्तमं पापबन्धाच्च शापाच्च ग्राहं चाद्भुतकर्मकृत् ऋषिभिस्तूयमानश्च देवगुह्यपरायणैः गतः स भगवान् विष्णुर्दुर्विज्ञेयगतिप्रभुः गजेन्द्रमोक्षणं दृष्ट्वा देवाशक्रपुरोगमाः ववन्दिरे महात्मानं प्रभुं नारायणं हरिं महर्षयश्चारणाश्च दृष्ट्वा गजविमोक्षणां विस्मयोत्फुल्लनयना संस्तुवन्ति जनार्दनं प्रजापतिर्पतिब्रह्मा चक्रपाणिविचेष्टितं गजेन्द्रमोक्षणं दृष्ट्वा इदं वचनमब्रवीत् य इदं शृणुयात् नित्यं प्रातरुत्थाय मानवः प्राप्नुयात् परमां सिद्धिं दुःस्वप्नस्तस्य नश्यति गजेन्द्रमोक्षणं पुण्यं सर्वपापप्रणाशनं कथितेन स्मृतेनाथ श्रुतेन च तपोधन गजेन्द्रमोक्षणेनेह सद्यः पापात् प्रमुच्यते एतत् पवित्रं परमं सुपुण्यं संकीर्तनीयं चरितं मुरारेः यस्मिन् किलोक्ते बहुपापबन्धनात् लभ्येत मोक्षो द्विरदेन यद्वत् अजं वरेण्यं वरपद्मनाभं नारायणं ब्रह्मनिधिं सुरेशं तं देवगुह्यं पुरुषं पुराणं वन्दाम्यहं लोकपतिं वरेण्यम् पुलस्त्य उवाच एतत् तवोक्तं प्रवरं स्तवानां स्तवं मुरारेर्वरनागकीर्तनं यं कीर्त्य संश्रुत्य यत्तथा विचिन्त्य पापापनोदं पुरुषो लभेत इति श्रीवामनपुराणे वामनप्रादुर्भावे गजेन्द्रमोक्षः समाप्तः।